समाक्षिप्तम् बहिराकाशवर्ती जीवः एव स्यात्, जीवश्च आपाततः परमेश्वर एव। तो तत्र सांकर्येण यथा पुरा प्रोक्तं क्व अंतराधिकरणे अंतराधिकरणे प्रोक्तम् आसीत् यत् परमेश्वरः तत्र जीवविशेषः हिरण्यगर्भः परमेश्वराभेदेन अपि जगज्जन्मादिहेतुः अर्थात् सृष्टा भवितुं शक्नोति। तस्यापि किं सर्वलोकेषु तस्यापि द्युभुवा तत्र सर्वाधारत्वं और सर्वाधारत्वं सर्वव्यापकत्वं च सिद्ध्यति। एवं यः अपि प्रोक्तं यत् ये बाढं हृदयान्तरवर्ती आकाशः भवति भवतां परमेश्वरः, तो तस्य तत्तु जीवावच्छिन्ने आकाशे सति अपि जीवस्यपि एवं भूतं जीवस्यापि हृदयाकाशवर्तित्वं कथं न सिद्ध्येत। तो तत्र प्रोक्तम् एकस्तु आकाशः हृदयाकाश अंतरवर्ती और द्वितीयः हृदयाकाशस्य आधारत्वम्। हृदयाकाशस्य अंतर्वर्तित्वं जीवादीनां वरं स्यात्, किन्तु काशस्य धारकत्वं केवलं परमेश्वरस्य एव भवति। अनया युक्त्या तत्र औपसंहारिकैरपि बहुभिः श्रुतिलिङ्गैर अभ्यस्तस्य अपि अनेकस्य आकाशशब्दस्य दहरत्वलिङ्गं च लिङ्गस्य च बाध्यत्वात् उत्तरेभ्यः श्रुतिलिङ्गेभ्यो दहराकाशः परमेश्वर एव इति युक्तम् इत्यभिप्रायः। अन्यत्र स्मादपि श्रुतयः उदाहर्यन्ते। तत्र सुपां सुप्लुगि इत्यनेन एकवचनस्य और षष्ठी इत्यस्य विभक्ति व्यत्यय वर अत्र लिङ्गव्यत्ययेन यत् इति एतदिति दहराकाशः व्यत्ययो बहुलम् इत्यादिभिः एतद्दिति दहराकाश एव साधितं। तत् अस्माभिः यः तद्दिनं विचारितम् आसीत्। इदानीं हिरण्य निधि दृष्टान्तेन न विन्देयुरेवमेव इमाः सर्वाः प्रजा हर हर गच्छन्त्य एतं ब्रह्मलोकं न विन्दन्ति। यद्यपि न विन्दन्ति यथा तत्र हिरण्यनिधिः कस्यचित् प्राङ्गणे निखनितं स तस्योपरि भ्रमणं करोति, तो तत्र तेन न ज्ञातं हिरण्यनिधिः वर्तते। अज्ञात्वा एव तस्योपरि वर्तमानः सन्नपि तेन हिरण्यनिधि न ज्ञायते और स तु केवलम् उपरिष्टादेव तस्योपरि भ्रमणम् उपरि संचरन्तो न बिन्दुः एवमेव इमाः सर्वा प्रजा हर हर गच्छन्त्य एतं ब्रह्मलोकं न विन्दन्ति। ये स्वमपि तो भवति यत् शास्त्रे प्रोक्तं स्वात्मानं जानाति अर्थात स्वं प्राप्नोति इति कृत्वा भगवतः तत्र अंजसैव सुषुप्ति काले सर्वो जनाः स्वपिति एव स्वमपीतः भवति इति वचनात् ते सर्वे कथं मुक्ताः न भवन्ति, पुनः ततः वित्थानं कथं भवति सुषुप्ति अवस्थातः। तो तत्समाधानाय एतं ब्रह्मलोकं न विन्दन्ति अनृतेन हि प्रत्यूढाः, अमृतेन अनिर्देन इव हि प्रत्यूढाः। अनृतेन ते सर्वे प्रत्यूढाः प्रच्छन्ना आच्छन्नाः सन्ति, अतएव ते ब्रह्मलोकं न विन्दन्ते। श्रवणं क्यों बोवी भट्ट जी? जी जी स्वामी जी, ब्रह्मेंद्र स्वामी। एष ब्रह्मलोकः सम्राट् इति होवाच। ब्रह्मलोक शब्दस्य तत्र ब्रह्मलोकं न विन्दन्ति, अत्र ब्रह्मलोक शब्दस्य तस्मिन् दृष्टः। अन्यत्रापि भगवता भाष्यकारेण अपि छान्दोग्य तत्र बृहदारण्यकादौ ब्रह्मलोक ब्रह्मज्ञानम् एव भवति। ब्रह्म एव ब्रह्मलोकः, तत्र ब्रह्मणः लोकेतर गमनं यतो हि अस्मदादीनां पक्षे मोक्षः न मन्यते, अतएव ब्रह्मलोक ब्रह्मज्ञानम् एव ब्रह्मलोकः। तस्मिन् दृष्टः येष ब्रह्मलोकः सम्राडिति होवाच इति किं च मा भूदगति शब्दोः अन्यत्र दर्शनम्। अस्मिन् प्रकरणे सर्वासां प्रजानां अहः श्रूयमाणं गमनं ब्रह्मलोक शब्दस्य
परमेश्वरस्य दहराकाशत्वे पर्याप्तं गमकम् अत्र दृष्टान्ते किञ्चित् वैषम्यं वर्तते। हिरण्यनिधि दृष्टान्तेन और गतिशब्दयोरन्यत्र दर्शनं न स्यात्। हर हर गच्छति इति हर हर गच्छन्ति तत्र गमनं ब्रह्मलोकशब्दस्य इति मा भूत्, किन्तु परमेश्वरस्य दहराकाशत्वे अस्य मंत्रस्य पर्याप्तं गमकं वर्तते। अर्थात अनेन मंत्रेण अनेन वाक्येन परमेश्वर एव दहराकाशे, दहराकाशः परमेश्वर एव इति पर्याप्तं सिद्ध्यते। अस्यैव दहरादिकरणस्य अग्रिमे सूत्रे धृतेश्च महिमनो अस्या अस्मिन् उपलब्धेः। धृतिः एष सेतुर्विधरणम् एष सेतुर्विधृतिरेषां लोकानां संभेदाय इति जगद्विधृतिः परमेश्वरस्य महिमा अस्मिन् दहराकाशे उपलभ्यते। अस्यैव उपोत्पुरा एक सेतुः इति पदस्य जलराशिद्वयोः किं पृथक्करणाय, जलराशिद्वयोः पृथक्करणाय यत् बन्धनं भवति। सेतु इत्यस्य बन्धनं, सेतुबन्धनं तत्र भवति, वस्तुतः सेतुरेव बन्धनं। तो सेतुबन्धनं तत् तस्मिन् धृतेश्च तत् य आत्मा स एष सेतुर्विधृतिः। य आत्मा येषां लोकानाम् असंभेदाय, लोकानाम् असंभेदाय, लोकानां यत् पूर्वमेव भूरादिलोकानां यद्वा ब्रह्मादिलोकानाम् असंभेदाय सेतुर्विधृतिः। लोकानाम् अन्योन्यविच्छेदः मा भूत्। सर्वेषां सर्वेषु एव लोकेषु यतो हि सर्वेषां द्युभुवादि आधारत्वम् और सर्वव्यापकत्वम् एकस्यैव परमेश्वरस्य वर्तते। अतएव एतेषां विधरणं संयोजकं सर्वेषाम् असंभेदाय स एष स य एष आत्मा इति जगद्विधृतिः परमेश्वरस्य महिमा अस्मिन् दहराकाशे उपलभ्यते। तत्र तत् किमासीत्, यत्किमपि बहिराकाशे वर्तते तद् हृदयाकाशेऽपि वर्तते इति वाक्यात् तस्य, किन्तु हृदयाकाशे यत्किमपि वर्तते यच्च न वर्तते येषां कश्चित् सन्धायकः वर्तते यद्वा ते पृथक् पृथक्त्वेन पृथक्तया एव तत् हृदयाकाशे स्थिताः तत् एवं यदि शङ्कायाः अत्र समाधानं क्रियते। धृतेश्च अथया आत्मा ससेतुर्विधृतिः येषां लोकानां संभेदाय इति जगद्विधृतिः परमेश्वरस्य महिमा अस्मिन् दहराकाशे उपलभ्यते। धृतिश्च परमेश्वर महिमा। तत्र धृतिश्च नाम धारणं, धारणादि सर्वेश्वर एष भूताधिपतिरेष भूतपाल एष सेतुर्विधरणं येषां लोकानाम् असंभेदाय इति श्रुतेः। अतोपि दहराकाशः परमेश्वरः। दहराकाशस्य परमेश्वरत्वस्य उपोद्बलकत्वेन अपरं सूत्रम् अपरापि युक्तिः प्रस्तौति। अस्य शिवार्गमणिदीपिका अवलोक्यते। अस्य मूलं श्रीकण्ठभाष्यं सम्यक् अधिगतम्। क्यों जी पंडित जी? जी स्वामी जी। अच्छा, गतिशब्दाभ्यां तथा हि दृष्टं लिंगम च। ये गति ब्रह्मलोकनं विन्दति गच्छन् अहरह गच्छन् अहरहर गच्छन्ति ब्रह्मलोकं न विन्दन्ति। तत्र गतिशब्देन तथा हि दृष्टं लिंगम च अर्थात न चेद एतेषां संसारिणी संभवो अस्ति इति भावः। दहराकाशस्य इदानीन्तन उपासक देहावच्छिन्नतया उच्यमानत्वात्। तत्र युक्ति उदाहरणं भवता स्मर्यते। उदाहरणम् आसीत् कुसूलस्य। यदा कुसूले संभृतं अन्नं नष्टे कुसूले विशीर्यते, यथा वा दधि पूर्णे घटे भजने कुंभे दधि इत्यादीनां अपि नाशः भवति। एवं देहाधारत्वे सति देहावच्छिन्ने
हृदयाकाशे तत्र मुष्टिपरिमिते आसीत् अर्भकौकत्वात् नित्यायत्वात् इत्यस्मिन् सूत्रे अर्भकौकत्वात् इत्यस्य सूत्रव्याख्यानावसरे अस्य बहु विस्तीर्णं अध्ययनं विहितम् अस्माभिः। तस्य दहराकाशस्य मुष्टिपरिमिते आकाशे यत्किमपि विद्यते तत्सर्वं नष्टे शरीरे तत्सर्वं नश्यति और तस्मिन् यद् वर्तते तच्च नश्यति। तो एवं सति कथं संसारिणी दहराकाश शब्दस्य जीवपरत्वे संसारी जीवपरत्वम् अंगीकरणीयम्। अथ यदस्मिन् अस्मिन् ब्रह्मपुर इत्यादिना दहराकाशस्य इदानीन्तनोपासकदेहावच्छिन्नतया उच्यमानत्वात् न चेतेषां संसारिणी संभवो अस्ति इति भावः। तो एतेषां ये अपहतपाप्मत्वादि गुणानां यद्वा तत्र दहराकाशस्य शरीराद्यवच्छिन्नत्वं तत्र दहराकाशे संसारिणी तस्य संभवः न भवति इति भावः गतिशब्दाभ्यां तथा हि दृष्टं लिंगं च। कथं न संभवति? गतिशब्दाभ्यां ब्रह्मलोकं न विन्दति इत्यत्र ब्रह्मलोक शब्दस्य परमाकाश शिवपद परत्वं युक्तम्। शिवपरत्वं युक्तम्, परमाकाश शिव पदपरत्वं वा युक्तम्। अरश्च अरश्च वैण्यश्च अर्णवौ ब्रह्मलोके तृतीयस्यामितो दिवि इति यत्रैव प्रकरणे तत्र तस्य प्रयोग दर्शनात् तत्र कृपते षष्ठी समासे बुद्धिस्थे निपातस्थ पतिन्याय न्याय न्याय अनवतारात् बुद्धिस्थे निषादस्थ निषादस्थपति न्याय निषादस्थपति न्यायः यद् निषादराजस्य अन्यत्र कस्मिन्नपि यज्ञे अधिकारः न भवति। यज्ञे अनवकृप्तः भवति, किन्तु वास्तुयागे स्थपतियागे स्थपतियागे यस्य भवति एव अधिकारः। तो एवमेव तृतीयस्य अत्र अरश्च वैण्यश्च अर्णवौ ब्रह्मलोके इत्यत्र अस्मिन् प्रकरणे तस्य ब्रह्मलोक दर्शनात् तत्र क्लिप्ते षष्ठी समासे यदि षष्ठी तत्पुरुष समासः अत्र स्यात् तो बुद्धिस्थित निषादस्य निषादस्थपति न्यायः अत्र न लगति। अर्थात् निषादस्थपति न्यायः अत्र तस्य प्रसंगः नास्ति। तस्माद् ब्रह्मलोक शब्दः तावत् न सिद्धांत साधकः। हरः ब्रह्मलोकं तदिदम् अस्मिन् ब्रह्मपुर ब्रह्मलोकं न विन्दति। तो सिद्धांत साधकः ब्रह्मलोक शब्दः न भवति। तर्हि किम्? एवं च अहरः गतिश्रवणम्। सूत्रं किं वर्तते? अहरः गतिशब्दाभ्यां तथा हि दृष्टं लिंगं च। अहरः प्रतिदिनम् अहरः रात्रौ सर्वो जनः स्वपिति। तो तत्र अहरः तत्र दिवावसाने सर्वो जनः स्वपिति और सुषुप्तौ कारणावस्थायां लीनं भवति और ततः सुषुप्त्यवस्थायाः साक्षिणी एकाया वृत्तिः वर्तते तस्याः वृत्तिरेव चर्ममनोवृत्तिरेव ब्रह्मणः आत्मा स्वात्मा भेदेन अप्युपगमगत्वं मन्यते कश्चित्। तो तत्र ब्रह्मलोके अत्र अस्मिन् प्रसंगे ब्रह्मलोकं न विन्दति। ये तेषामसो विरजो ब्रह्मलोको न येषु जिम्मम् अनृतं न वाया तत् अनृतं न माया। ये किं वर्तते? तपश्रद्धे ये उपोसत्यरण्ये शान्ता विद्वांसा भैक्षचर्यं चरन्ति तेषामसो विरजो ब्रह्मलोको न येषु जिम्मम् अनृतं न माया। तो एवं महता कष्टेन भैक्षचर्यं चरन्तः श्रद्धा युक्ताः ये अरण्ये निवसन्ति विशुद्धसत्त्वाः तेभ्यः यद् प्राप्यते तत् सर्वेभ्यः अंजसैव प्राप्यते ब्रह्मलोकम् इत्येव दुरवस्था स्यात्।
तस्मात् ब्रह्मलोकशब्दस्तावत् न सिद्धान्तसाधकः एवं च अहरः तद्गतिश्रवणम् असम्भव तदर्थकत्वाद् अर्थवादमात्रम् इति गतिरपि न साधिका गतिशब्दाभ्याम् ये शब्देन शब्दः अपि तस्य ब्रह्मलोकस्य सिद्धान्तसाधकः न भवति और गतिः अहरहर गच्छन्तन्न विन्दति अनृतेन प्रत्यूढाः इत्यादि वचोऽपि द्वितीयम् अहरः गमनम् अपि तत्र व्युत्थानं तद् अनेन ब्रह्मलोकं गमनं ब्रह्मलोकात् व्युत्थानं तस्य तेनापि यत् प्राप्यते तस्य ब्रह्मलोके की नामता एव तस्य संज्ञा भवितुमर्हति वस्तुतः ब्रह्मलोकः ब्रह्मलोकशब्दः और तद् ब्रह्मलोकगमनम् अपि तत्साधिका अर्थात सिद्धांत साधिका सिद्धांत साधकम न भवति न तत् साधिका इति आशंका निराकरणाय अहरः गतिश्रवण संभव पूर्वकम पूर्वकत्वाद अर्धवाद मात्रम इति गतिरपि न तत्साधिका यदि ब्रह्मलोकम न गच्छति तो तर्हि तो तद यथा इति अनर्थेन इति पूर्वोत्तरवाक्ये अपि उपात्ते न विन्दति इत्युक्तस्य हर ब्रह्मलोक गति अज्ञानस्य अनर्थेन इव हि प्रत्यूढाः हिरण्यनिधि दृष्टान्तः पुरा प्राप्तम् स्वाभ्यन्तरे यथा स्वपादाधस्तः हिरण्यनिधि निखनितायाः हिरण्यनिधेरुपरि चलति कश्चित् परिभ्रमति किन्तु हिरण्यनिधिं न जानाति क्व स्थितः इति तेन स तु खेदखिन्नः अहम् अतीव विपन्नः मम पार्श्वे धनं नास्ति इत्येव चिन्तयन् स खेदखिन्नः वर्तते एवमेव सर्वो जनाः न विन्दति कथं न विन्दति अनृतेन इव प्रत्यूढाः तत्र हिरण्यनिधि दृष्टान्ते अनृतं भवति हिरण्यनिधेः अप्राप्ति हेतुः तत्र अनृतेन हिरण्यनिधि अज्ञानं भवति हिरण्यनिधि दृष्टान्ते हिरण्यनिधि दृष्टान्ते उपरि न विन्देयुः एवमेव इमा न विन्देयुः अर्थात अज्ञानेन न जानन्ति एवमेव तत्र सुषुप्ति प्रलय अवस्था साक्षिणी काचित् वृत्तिः वर्तते तया वृत्त्या स्वप्रकाशात् मनः स्वात्माभेदेन अभ्युपगमः भवति इति गुरुशास्त्रसम्पर्क गुरूपसदनादिविधौ अत्र आगमिकपक्षे पाशुपतानां मते तु श्रवणमनननिदिध्यासन साक्षात्कार परम्परातः ये स्वात्मान् आत्मनः शिवत्वं न जानन्ति ते तत्र आसन्नः प्राप्ताः अपि ततः पुनः व्युत्थानं भजन्ते क्यों जी शोभनम इस अत्र अच्छा इस युकार अर्थ का अनृतेन केवली प्रत्युढा युकारा इव कथं उच्यते सः तत्र अनृतं न तु जीवं ये यः तत्र गच्छति अर्थात प्रजा प्रजा अनृत यह ब्रह्मलोकम वस्तुतस्तु ब्रह्मणः सर्वभूतात्मत्वात् नित्यप्राप्तत्वात् नास्ति क्वापि विपरिलोक आवर न दृशुर्दृशेर विपरिलोको विद्यते अविनाशित्वात् अतः इव इवकारः वस्तुतः अनृतम् अपि तत्र नास्ति सत्यमचेति नित्यप्राप्तत्वात् तथैव नित्यप्राप्तं तत्र हिरण्यनिधि चैत्रः हिरण्यनिधे निखनितायाः उपरि सञ्चरति तेन न ज्ञातं तेनेव हिरण्यनिधिः मैत्रस्य न भवति सत्यम् अस्य दृष्टान्तः केचन एवमेव अस्य दृष्टान्ते क्वचित् ब्रह्मणं कुर्वन्ति यत् कस्यचित् पूर्वजेन हिरण्यनिधिं तत्र निखनित्वा पुत्राय न उपदिष्टा क्वचित् तत्र संकेतं न दत्तं तो संकेताभावेपि स हिरण्यनिधिः कस्यचित् अन्यस्य तु न भवति तो एवमेव सर्वभूतात्मकत्वात् सर्वान्तर्यामित्वात् ब्रह्मणः नित्यप्राप्तत्वात् तत्र नित्यप्राप्तत्वं स्वप्रकाशात्मकत्वात् तो अनृतेन इव हि प्रत्यूढाः अनृतेन
प्रत्यूढ़ा नाम अनृतेन स्वात्मा आत्माज्ञानं परमात्मज्ञानं विना देवाप्यसुराः एवमेव यापि योजनीय पुनः आत्मज्ञानं विना न विन्दन्ति न प्राप्नुवन्ति वस्तुतः तत्र परिवर्णं नास्ति आवरणं नास्ति वस्तुतः नास्ति एव नास्ति आवरणं नास्ति कस्य स्यात् आवरणस्य आश्रयः कः भवति प्रमाता वा प्रमेयः वा अ, सत्यं तो तद्यथा हिरण्यनिधिम् इति भूतलान्तरहित भूतालान्तर्गत हिरण्यनिधि अज्ञान दृष्टान्तेन च उपपादनात् नेदम् अथर्ववादमात्रम् इत्यहरः गतिः तावद् उपपादनीया तो अत्र हिरण्यदृष्टान्तेन तत्सर्वं केवलं यथा गार्गी ये एनम् अक्षरम् अविदित्वा अस्मात् लोकात् प्रैति सकृपणः यदि तत्र सकृपणः तत्र अथर्व अर्थवादः एवं ब्रह्मलोकशब्दः अपि समानाधिकरण्येन अत्र अर्थवादः एव स्यात् भूतलान्तर्गतहिरण्यनिधि अज्ञानदृष्टान्तेन दार्ष्टान्ते उपपादनात् नैदम् अर्थवादमात्रम् इति अहरहर गतिः ये कदाचित् अर्थवादमात्रम् एव स्यात् यदा तेन ज्ञात्वेपि एवं सन्निहितेपि लेकिन साहित्यकारेषु विप्रलम्बशृङ्गारः परिभाष्यते अङ्गस्थितेऽपि दयिते कोऽयं प्रलापः लाधासुधानिधिस्तोत्रे वर्तते अङ्कस्थितेऽपि दयिते तो एवं तद्वदत्र तत्र अर्थवादमात्रम् अत्र नास्ति अहरः गतिः तावदुपपादनीया अहरः सुषुप्तिदशायां गतियोग्यं च हार्दं ब्रह्मैव ब्रह्मलोकशब्दोऽपि समानाधिकरणसमासेन ब्रह्मपर एव वक्तव्यम् वक्तव्य इति भावः ब्रह्मलोक इति ब्रह्म एव न तु ब्रह्मलोकः कश्चित् ये सुषुम्ना नाड्या सुरमण्डलं भित्त्वा यत्र ब्रह्मलोकं गच्छति कौशितिकी उपनिषदि त्वस्य बहु विस्तरः वर्तते आर्तवोऽस्मि आर्तभागः तत्र गत्वा ब्रह्मा चतुर्मुख आसः अस्य विद्यायां तं पृच्छति भवान् कः तो यदि पृच्छेत् एवं पृच्छेत् चेत् कौशितकी उपनिषद् ब्रवीति तं प्रति ब्रूयात् अहम् आर्तवोऽस्मि आर्तभागः आर्तभागः ब्रह्मासने तम् उपावेशयति किन्तु तत्रापि ब्रह्मलोके गत्वापि स्वात्मा भेदेन अभ्युपगमं विना तत्र कृतकृत्यता न भवति लोकेतरगमनम् एव तत्र भवति तो अत्र ब्रह्मलोकस्य अपि क्षयिष्णुत्वं भवति न वा जी बॉबी भट्ट जी जी स्वामी जी चतुर्युग सहस्रेण हर हराणमुच्यते अहर ब्रह्माणमुच्यते ब्रह्म चतुर्मुख सहस्रेण चतुर्युग सहस्रेण अहर ब्रह्माणमुच्यते पितामह सहस्रेण विष्णुस्तु घटिका स्म विष्णुरेकस्मिन्नेव घटिकायाम् एक सहस्र ब्रह्माणः परिवर्त्यन्ते एवं रुद्रस्य कलार्धे विष्णोरहित संख्यातः कलार्धम रौद्रमुच्यते रुद्रस्य अर्बुद संख्यातः ब्रह्माक्षर समुद्भवः तो एक अर्बुद रुद्राणां परिवर्तने जाते अक्षर ब्रह्मणः समुद्भवः भवति तो एवं ब्रह्मणः क्षयिष्णु ब्रह्मलोकस्य कृते तस्य प्राप्त्यर्थं श्रुतिः जनान् किमर्थं प्रेरयेत् अत एव ब्रह्म इति पदेन तत्र समानाधिकरण्येन ब्रह्म एव ब्रह्मलोकः श्रवणम् जी स्वामी इति तत्र प्रकरणार्थं तत्र प्रकरणे अस्मिन् प्रकरणे एवं भवति नो चेत् ब्रह्मलोकः वैकुण्ठलोकः अपि भवति वैकुण्ठलोकः भवति न वा
तर्हि भगवतः नाम एव वैकुंठ। वैकुंठ और वैकुंठ लोक इति उभयोः समानाधिकरण्यं समानाधिकरण समासः वर्तते। वैकुंठः भगवान् विष्णुरेव वैकुंठलोकः। विगता कुंठा यस्य स विकुंठः तस्य विकुंठे भवः वैकुंठः तस्य लोकः वैकुंठः। तो वैकुंठ एव वैकुंठ लोकः। वैकुंठ लोक एव वैकुंठः अर्थात भगवान्। इहापि समानाधिकरण्य समा अधिकरण समासेन ब्रह्मपर एव वक्तव्यम् इति भावः। ननु हार्दे ब्रह्मणि जीवस्य अहरहरेवं गति उपादने हृदयावच्छिन्ने भूताकाशेऽपि सा निवारयितुं न शक्य। अहरः तु तस्य प्रत्युत्तरं श्रुतिः एव ब्रवीति। अहरः ब्रह्म अहरः गच्छन् प्रतिदिनं हृदयावच्छिन्ने भूताकाशेऽपि सा निवारयितुं न शक्यते। गतिस्तावद् भूताकाशेऽपि सम्भवति। ब्रह्मलोकशब्दोऽपि तत्प्रकरणगत ब्रह्मलोकशब्दान्तरे कृप्तेन षष्ठीसमासेन परमाकाश इव हार्दे भूताकाशेऽपि उपपद्यत इति आशंका निराशंका किमासीत्। तो यत्र भवतां महाराः गच्छति इति हृदयाकाशेऽपि सम्भवति। हृदयाकाशे किं वै माण्डुक्यश्रुतिः कारिकासु लिखितं दक्षिणाक्षमुखे विश्वं मनस्यन्तस्तु तेजसम् आकाशे हृदय प्राज्ञः त्रिधा देहे व्यवस्थितिः। हृदयाकाशे प्राज्ञः सुषुप्त्यभिमानी प्राज्ञः भवति। तो सर्वो जनाः स्वपिति केवलं कारणावस्थायां सर्वेषां कारणावस्थापर्यन्तं सर्वेषां गतिर्भवति। निश्येन षष्ठिदर्भिनः यथा नीडाः नीडं प्रति पक्षिणः अस्तमिते सूर्ये सर्वे पक्षिणः नीडं प्रति धावन्ति एवमेव जीवः जागृतावस्थां समापय्य तदनन्तरं सुषुप्ति अवस्थाम् अनुभूय स्वप्नावस्थाम् अनुभूय सुषुप्ति अवस्थायां लयं प्राप्नोति। किन्तु तत् अनृतेन प्रत्यूढः न जानाति। यत् सुषुप्त्याः परतरे किं तुरीयावस्था याः तुरीयावस्थायाम् एव स्वसंविदाकारतया स्वप्रकाशात्मना मया अवस्थीयते तन्न जानाति। एवं अजानानः जीवाः हृदयाकाशपर्यन्तम् एव गच्छन्ति ततः पुनः व्युत्थानं भवति। एवमेव प्रोक्तम् अहरः गच्छन् प्रतिदिनं गच्छन्। तो गतिशब्दयोः एव तत्र शङ्कायाः अवसरः एव निर्मूलितम् इति आशंका। हार्दे भूताकाशे उपपद्यत। अत्र भूताकाश इति पदेन आकाशे च हृदि प्राज्ञ इति वचनात् आकाशे भूताकाशः न भवति इति का वक्तुं समर्थः। भूताकाशम् अपेक्ष्य अपि सूक्ष्मतरं व्यापकतरं ये परमाकाशः यः परचिद्गगनं न भवति इत्यपि वक्तुं न शक्यते। तो भूताकाशे अपि तत् हार्दे भूताकाशे अपि उपपद्यते। तत्र गत्वा लयं प्राप्य पुनः ततो व्युत्थानं भवति। एवं श्रुतिवाक्यं श्रुतिवाक्यस्य तात्पर्यं किं निश्चय तस्य श्रुतिवाक्यस्य अध्यवसायः शक्यते। तत्र सूत्रशेषं व्याचष्टे। एको ये श्रुतिवाक्येषु वादिना यत् आशङ्कितुं शक्यते तत्सर्वं पूर्वम् एव उत्तरवाक्ये तस्य समाधानं जातम्। अतएव सर्वज्ञकल्पस्य परमेश्वरस्य वाक्येषु यदि कस्यचित् प्रमाणगत संशय विपर्यय विपरीत भावना असंभावना इत्यादि दोषः स्यात् तन्निराकरणाय न्यायप्रस्थानं प्रवृत्तम्। स्पष्टलिंग विचारः स्पष्टलिंग विचारः स्पष्टलिंग विचारः तर्हि तत्र भवति प्रमातुः दोषे। वेदांत प्रक्रियासु प्रमातुः प्रतिबन्धेनैव प्रमाणे
प्रमाणे असंभावना विपरीत भावना और किं भवति असंभावना और विपरीत भावना इत्यादि दोषाणां दोषाः प्रसज्यन्ते। शुद्धान्तः अत्युत्तमाधिकारिणाम् अधिकारी विषये किमपि ऊहा तर्कः नापेक्षते। केवलं श्रुतिवचोभिः यूपाहवनीयादिवत् शास्त्रीयेणैव महावाक्येन ये अनृतेन इव हि प्रत्यूढः अनृतेनैव हि प्रत्यूढः यत् प्रोक्तं तत्र अनृतेन प्रत्यूढः अनृतं भवति अज्ञानं। यावत् गुरूपसदनादिभिः महावाक्यार्थश्रवणादिभिः स्वात्माभेदेन तत्र कारणावस्थातीतः स्वात्मानं यावत् न प्रत्यभिजानाति न प्रत्यभिजानाति तावदमात्रम् एव हरः तस्य गमागमः भवति। तो सूत्रे दृष्टशब्दः चेतो अर्पणनिगदात् तथा हि दर्शनम्। अस्मिन् सूत्रे दर्शन शब्द इव भावप्रत्ययान्त ये कर्मणि ये निष्ठा यद्भवति निष्ठा भावे वर्तते न तु कर्मणि। क्व अस्मिन् चेतो अर्पणनिगदात्। ये चेतो अर्पणनिगदात् स्मर्यते सूत्रं स्मर्यते वा विजय? नहीं। स्थानान्नेति चेत न चेतो अर्पणनिगदात् तथा हि दर्शनम्। ये सूत्रमासीत्। ये गायत्री मंत्र विषये गायत्री प्रतिपाद्यः ब्रह्म भवति अन्यः कश्चित् वा यद्वा गायत्र्याः प्रतिपाद्यः ब्रह्म भवति गायत्री छन्दमात्रम् एव भवति इत्यस्य विचारः अस्माभिः क्व कृतम्। छन्दो विधानान्नेति चेत न चेतो अर्पणनिगदात्। तो अस्मिन् दृष्ट शब्दः तथा हि दर्शनम्। सर्वान्ते सूत्रान्ते किं लिखितं? चेतो अर्पणनिगदात् तथा हि दर्शनम्। तो तथा हि दर्शनम् अस्मिन् दर्शन शब्दस्य को अर्थः? दर्शन शब्द यथा तथा हि दर्शनम् ये भाव प्रत्ययान्त न तु कर्मणि निष्ठान्त। ये दर्शनम् इत्यस्मिन् रामस्लाइमाभागा ये कथवतु वर्तते। नहीं, ल्युट् प्रत्ययान्त ल्युट् भावे ल्युट् दर्शनम् इत्यपि निष्ठायां प्रयुज्यते। नहीं सर, दृष्टमिति निष्ठायामिति तो कर्मणिति भवितुमर्हति, निष्ठा तो नास्ति। दर्शनमिति ल्युट् प्रत्ययान्त। अत्र लिखितं दर्शन शब्द इव। अत्र दर्शन शब्दः भाव प्रत्ययान्तः न तु कर्मणि निष्ठान्तः। कर्मनिष्ठान्ता इति कर्मणि प्रत्ययान्ता इति सम्पदा। कर्मनिष्ठा तो नास्ति सम्पदा। किन्तु अत्र तु लिख्यते दर्शन शब्दः भाव प्रत्ययान्तः। इति सत्यं सम्पदा। भावे ल्युट् दर्शनं प्रत्यक्षकरणं प्रत्यक्षीकरणं दर्शनं साक्षात्करणं नहीं दर्शनं। कृतं दर्शन शब्दः निष्ठान्ता अत्र ल्युट् प्रत्ययः वर्तते। अच्छा ये निष्ठा ल्युट् प्रत्यय दर्शनं तथा हि दर्शनम्। तथा अनुभवः तथा दर्शनम् अनुभवः इति अग्रे अधिकं वर्तते। तथा च दृष्टशब्दस्य गमनं दृष्टं ब्रह्मलोकशब्दस्य तस्मिन् दृष्ट शब्दस्य गतिशब्दविशेषणत्वेन निवेशनं फलितार्थ प्रदर्शनं सौत्र दृष्ट पद योजना परम अपितु तथापि दृष्ट शब्द योजना परम। तो यथा अस्मिन् सूत्रे चेतो अर्पणनिगदात् तथा हि दर्शनम् अस्मिन् दर्शनं भावे भाव प्रत्ययान्तः न भवति किन्तु निष्ठान्तः कर्मणि निष्ठान्तः भवति। अच्छा तो ये अत्र निष्ठा नास्ति दर्शनम्। दृश्य दर्शनी कश्चित् अन्य गणस्य धातुर्भविष्यति। दृष्ट शब्द निष्ठान्ता सम्पदा निष्ठा प्रत्ययान्तः दृष्ट शब्द। तो तत् दृष्टम् इति रूपं भविष्यति दृष्टम्। दर्शन शब्दस्तु निष्ठान्तः नास्ति। अच्छा तो अत्र यथा दर्शन शब्दः भाव प्रत्ययः शोन इति व्याकरण दिशापि कर्मणि निष्ठान्तः दर्शन शब्दः न भवति भाव प्रत्ययान्तः। तथा च दृष्ट शब्दस्य गतिशब्दौ प्रतिविशेषणतया पुल्लिङ्गत्वेन द्विवचनेन च भाव्यम् इति शङ्कायाः नावकाशः। दृष्टं तथा हि दर्शनात्
यथा अत्र तथा हि दर्शनात् इति दर्शनम् इति पदं चेत् दर्शनात् इ दर्शनात् तस्मिन् ल्युट् वर्तते दर्शनात् पञ्चमी जी जी हेतु पंचमी ल्युटे दर्शन तथा हि दर्शनात् अनुभव इति। अनुभव तथा च दृष्टशब्दस्य गतिशब्दौ प्रति विशेषणतया पुल्लिङ्गेन द्विवचने च भाव्यम् इति शङ्कायाः नावकाशः। जी दृष्टा गतिर्यस्य या दृष्टा गतिर्यस्य इति दृष्ट गति। दृष्टशब्दस्य हाँ जी भाष्ये गमनं दृष्टं ब्रह्मलोकशब्दस्य तस्मिन् दृष्ट इति दृष्टशब्दस्य गतिशब्दविशेषणत्वेन निवेशनं फलितार्थप्रदर्शनपथं न सौत्र दृष्टपदयोजनापरम्। ये फलितार्थप्रदर्शनपथं तत्र फलितार्थप्रदर्शनम् अपि अर्थक्रम एव भवति। जी सार्थक्रमे ब्रह्मलोकशब्दश्च तस्मिन् दृष्टः एष लोकः सम्राट् इति होवाच। अत्र दृष्टः ब्रह्मलोकशब्दश्च तस्मिन् दृष्टः इत्यनेन ब्रह्मलोकः सम्राट् इति उवाच। तत्र ये शास्त्रार्थः चलति ब्रह्मलोकशब्दः ब्रह्मपरः यद्वा लोकविशेषपरः। तत्र सूत्रान्तरस्य उदाहरणे यथा दर्शनम् इति पदे तथा हि दर्शनम् अस्मिन् सूत्रे भावप्रत्ययान्तः वर्तते न तु कर्मणि निष्ठान्तः। एवमेव भाष्येऽपि गमनं दृष्टं ब्रह्मलोकशब्दः तस्मिन् दृष्ट इति दृष्टशब्दस्य गतिशब्दविशेषणत्वेन निवेशनं फलितार्थप्रदर्शनपरं न सौत्र दृष्टपदयोजनापरं। सूत्रे तु तथा हि दृष्टं लिङ्गं च इति मात्रं वर्तते। तो अत्र सौत्रार्थपरं दृष्टशब्दः वर्तते न तु सूत्रपाठपरः। यस्तु अस्तु वा तथापि न विरोधः। वादिना अत्र किं भवति पूर्वपक्षेण यत् शङ्का उत्थापिता यत् आशङ्कितं तत् एवं सति अपि अत्र विरोधः नैवायाति। विशेष्यस्य पुल्लिङ्गद्विवचनान्तत्वेन निर्दिष्टत्वेपि पाणिनीये द्विगुरैकवचनम् इति सूत्रे द्विगुरेकवचनं सूत्रे लिंग सामान्य विषय लिंग सामान्य पुल्लिंग विशेषणत्वे नपुंसकलिंगवत् कर्मणो रोमन्थ तपोभ्यां वर्तिचरोः इति द्विवचनान्ते विशेषणे विशेष्यद्वयगत प्रातिस्विक एकत्व विवक्षया एकवचनवच्च अत्र नपुंसकैक वचनस्य च उपपत्तेः। अत्र पुनः अस्तु वा तथापि विरोधः नास्ति विशेष्यस्य पुल्लिङ्गद्वयवचनान्तरत्वेन। अत्र विशेष्यः किम्? ब्रह्मलोकः। एष ब्रह्मलोकः स एष ब्रह्मलोकशब्दश्च तस्मिन् दृष्टः एष ब्रह्मलोकः सम्राट् इति उवाच। विशेष्यः तत्र पुल्लिङ्गद्विवचनान्तत्वेन निर्दिष्टत्वेपि पाणिनीये द्विगुरैव एकवचनम्। ये द्विगुः एकवचनं ये सूत्रे ये कस्य संख्या पूर्वो द्विगुः अस्य निषेधः वर्तते। जी जी समाहारः अत्येव संपदः ये तो दिगु तत्व समाहारः एव समाहारे चाय मिश्यते भी एक वचनमेव संपदः। द्विगुरेकवचनम् इति सूत्रे लिङ्गसामान्य विषयः माभूत् किंच माभूत् गतिशब्दोपर अन्यत्र दर्शनम्। अस्मिन् प्रकरणे सर्वासां प्रजानाम् अहरहः श्रूयमाणं गमनं ब्रह्मलोकशब्दश्च परमेश्वरस्य दहराकाशत्वे पर्याप्तं गमकम्। यतो हि परमेश्वर एव दहराकाशः तो परमेश्वरस्य दहराकाशत्वे ब्रह्मलोकशब्दः पर्याप्तं गमकं। तत्र ब्रह्मलोकशब्दः दहराकाशभूतः परमेश्वर एव इति यावत् सुखेन राधान्तितुं शक्यते। संपद दहर पदस्य को अभिप्रायः? हृदयं अच्छा हृदयं दहर हृदयम्
परिधर पद्धतिं हृदयमारुणयोदहरम् उदरमुपासते यरिषुव्रतमसु कूर्मदृशः जी जी परिसर पद्धतिं हृदयमारुणयोदहरं तत उदगादनन्त तव धाम शिरः परमं पुनरिह यत्समेत्य न पतन्ति कृतान्तमुख अत्र पुनरिह यत्समेत्य तत्र ब्रह्म विरजानाड्याः ब्रह्मनाड्याः सुषुम्नानाड्याः सूर्यमण्डलं भित्त्वा और ब्रह्मरन्ध्रेण निर्गत्य सूर्यमण्डलं भित्त्वा ब्रह्मलोकप्राप्तिः यद्भवति तेन पुनः न स पुनरावर्तते तद्भवति यद्वा ब्रह्मलोकम् अपि अतीत्य यः स्वसंविदाकारतया स्वात्मानं स्वप्रकाशात्मानं स्वात्मानं प्रत्यभिजानाति तस्य न स भूयो विजायते न स तस्य पुनरावर्तनादीनि न भवन्ति एवं वा तो अत्र ब्रह्मलोक इति ब्रह्मलोकः ब्रह्मलोकस्य प्राप्तिः एव मोक्षः इति पक्षे अर्थात क्रममुक्तिपक्षः अत्र नाभिप्रेतम् न तो शांकरभाष्ये और न तो पाशुपतानां यद्वा ये अप्पय्य दीक्षित महाभाग अत्र संधायता केवलं यदि श्रीकण्ठभाष्यम् अधीयेत तो तेन तो क्वचित् कदाचित् बहुवैषम्यं प्रतीयते किंतु अप्पय्य तत् शिवार्गमणिदीपिका दिशा यदि सूत्रार्थं भाष्यं च अवलोक्यते तर्हि एवं तत्र बहुविरोधः नास्ति अत एव ब्रह्मलोकप्राप्तिः तत्र ब्रह्मलोकस्य क्षयिष्णुत्वं सर्वैः ज्ञातम् एव श्रुतिस्मृतिपुराणादिषु प्रसिद्धं ब्रह्मलोकम् तो अत्र ब्रह्मलोकः ब्रह्मलोके सति ब्रह्म एव ब्रह्मलोकार्थः क्वचित् ब्रह्मज्ञानम् एव ब्रह्मलोकः क्वचित् ब्रह्म एव ब्रह्मलोकः तो एवं अत्र सिस्थापिशितम् अनेन श्रीकण्ठाचार्येण किन्तु अत्र विशेषणे विशेष्यद्वयगत प्रातिस्विक एकत्व विषय विवक्षया एकवचनाय अत्र नपुंसकस्य एकवचनस्य च उपपत्तेः तो अत्र ये कर्मणो रोमन्थ तपोभ्यां लिंगवत् नपुंसक लिंगवत् कर्मणो रोमन्थ तपोभ्यां वर्तिचरो इति सूत्रे द्विवचनान्ते ये अत्र अस्मिन् सूत्रे रोमन्थ तपोभ्याम् अत्र द्विवचनं वर्तते जी रोमन्थ वर्ति चरोः जी रोमन्थ पूर्वपदे वर्ति धातुः और तप पदे तप उपपदे चर धातोः प्रत्ययः रोमन्थं वर्तयति इति रोमन्थ जी रोमन्थः तपश्चरति इति जी जी हाँ तपश्चरः विशेषणे विशेष्यद्वयगत प्रातिस्विक एकत्व विवक्षया एकवचनवच्च अत्र नपुंसकस्य एकवचनस्य च उपपत्तेः तो लिंगम सूत्र इति सूत्रशेषं व्याचष्टे किं च माभूत् तत्र माभूत् ब्रह्मलोकस्य तत्र माभूत् ब्रह्मलोकस्य किं नाम माभूत् तथापि न विरोधः तथापि न विरोधः इति अस्यैवत्र ब्रह्मणं चरति माभूत् इत्यस्य माभूत् गतिशब्दयोरन्यत्र दर्शनम् गतिशब्दयोः अन्यत्र दर्शनं तत्र भूयात् नवाभूत् माभूत् इति अवेदनस्य मलावृतत्व हेतुनोपादनं पुरुषार्थरूपेण निर्दिष्टान्तोपपादनं न गतिशब्दयोः परमेश्वरविषयत्व एव संभवति न भूताकाशविषयत्व इति भावः तो यदि अवेदनं हरः प्रजां न विन्दन्ति तो कथं न विन्दन्ति मलावृतत्वात् दृष्टान्ते हिरण्यगर्भ हिरण्यं निखनितं हिरण्यं न विन्दन्ति और दार्ष्टान्ते मलावृतत्व हेतुना अनृतेन इव प्रत्यूढ अनृतम् एव मलं तेन प्रत्यूढः जनाः स्वात्मानं स्वात्माभिः स्वप्रकाशात्मानं न विन्दन्ति पुरुषार्थरूप हिरण्यनिर्दिष्टान्तोपपादनं च गतिशब्दयोः परमेश्वरविषयत्व एव संभवति न भूताकाशविषयत्व इति भावः तो एतावता परमेश्वर भूताकाशयोः
यथा अत्र पूर्वपक्षेण प्रोक्तं यत् परमेश्वरः भूताकाश परमेश्वर एव भूताकाशः यतो हि परम आकाशात्मकः परमेश्वरः भूताकाशं न व्याप्नोति इति कथं वक्तुं शक्यते। तो तेन पर भूताकाश ये परमेश्वर एव आपाततः भूताकाश विषयत्वं तो गतिशब्दाभ्याम् इति उभयोः परमेश्वर विषयत्वं न संभवति न भूताकाश विषयत्वं न संभवति परमेश्वर विषयत्वं न संभवति भूताकाश विषयत्वं एव संभवति भूताकाश विषयत्वम् अपि वा संभवति वा संभवति इति पूर्वपक्षः आसीत् तद्देतावता निराकृतम्। धृतेश्च महिम्नो अस्या अस्मिन् उपलब्धेः इदानीं परमेश्वर एव दहराकाशत्वे पर्याप्तं गमकम् अन्यत्र कापि कापि युक्तिः अत्र न अपेक्षते। तो धृतेश्च महिमनो अस्या अस्मिन् उपलब्धेः अस्मिन् हृदयाकाशे दहराकाशे ये दृष्टान्तम् अस्माभिः क्वचित् दहर नाम हृदयम् दहरं हृदयम् अस्य श्रीमद्भागवतवेदस्तुत्यां वर्तते उदरमुपासते यऋषिवर्तमसु कूर्पदृशः कूर्पदृशः इत्यस्य श्रीधराचार्येण ये स्थूलदृश्वानाः भवन्ति स्थूलदृश्वानः स्थूलदृष्टियुक्ताः ते स्वाभ्यन्तरे स्वात्मा भेदेन महावाक्यार्थम् अधिगन्तुं ये न शक्नुवन्ति अथवा ये महावाक्यार्थे अनधिकृताः महावाक्ये अनधिकृताः ते भवन्ति पूर्वदृशः पूर्वस्थूलदृश्वानः। और अन्यत्र येषां एका परापिटीका वर्तते तस्यां पूर्वदृशः कूर्पवत् कूर्प अर्थात् संहृत इंद्रिय संचारवन्तः यम स्वहृदये दहरे उदरे वा उपासते उदरम उपासते उदरम ये अत्र द्वितीया सप्तम्यन्ते वर्तते अधिशिंस्थासां कर्म उदरम उपासते उदरे उपासते उदरम उपासते उदर उपासते इति वा अधिशेते वैकुंठम हरे अत्र द्वितीया सप्तमी अर्थे वर्तते अधिकरणे द्वितीया वर्तते द्वितीय अधिकरणे एव द्वितीया संपदा उपास्ते उपिति योगे कर्म प्रवचनी के उदरमुपासते यऋषिवर्तमसु कूर्पदृशः ऋषिवर्तमसु नाडीजालेषु ये ब्रह्मज्ञस्तु ते नाडीजालं नाडीजालशोधनादि एतेषां विना एव स्वात्माभेदेन ते अभ्युपगन्तुं शक्नुवन्ति किन्तु कूर्पदृशः स्थूलदृश्वानः महावाक्यार्थम् अधिगन्तुम् असमर्थाः अनधिकारिणः वा ते दहरविद्यायां दहराकाशम् उदरमुपासते यऋषिवर्तमसु कूर्पदृशः परिसरपद्धतिं हृदयमारुणयोदहरम् ये हृदयम् उदरोपार्यो पूर्व हृदयमारुणयो हृदयम् आरुणयोर्दहरम् अत्र हृदयं दहरम् इति हृदयस्यैव पर्यायत्वेन किं समीचीनं प्रतीयते शर्ममहाभाग एवम् आचार्य तत्र का विचिकित्सा उदरोपासते यऋषिवर्तमसु कूर्पदृशः न परिसरपद्धतिं हृदयमारुणयोदहरम् हृदयं दहरं हृदयपर्यायत्वेन एव अत्र दहर शब्दः प्रयुक्तः एवं पर्याय एव अन्यत्रापि दहराकाश इति हृदयाकाशस्य दहराकाश इति अपि पर्यायः श्रुत्यन्तरे वर्तते। तो पुरुषार्थरूप हिरण्यनिर्दिष्टान्तोपपादनं मा भूतिति अवेदनस्य मलावृतत्वहेतुना उपपादनं पुरुषार्थरूप हिरण्यनिर्दिष्टान्तोपपादनं च गतिशब्दयोः परमेश्वरविषयत्व एव संभवति न भूताकाशविषयत्व इति भावः। धृतेश्च चकारेण धृतेश्च एष सेतुर्विधरणं यद्वा अथय आत्मा सेतुः अथय आत्मा ससेतुर्विधृतिः लोकानाम् असंभेदाय जगद्विधृतिः परमेश्वरस्य महिमा अस्मिन् धराकाशे उपलभ्यते।
धृतेश्च महिमनो अस्यास्मिन् उपलब्धेः ननु वस्तु नाम धृति परमेश्वरो पारमेश्वरो महिमा तथापि धराकाशे स न श्रूयते। ये धृति ही सेषा एष सेतुर्विधरणं यद्वात्रापि एष अथ य आत्मा स सेतुर्विधृतिः अन्यत्रापि यः सेतुरीजानानां काठकश्रुतिः तत्र सेतुः नाम विधरणं धारणं तत्र परमेश्वर महिमा पारमेश्वर महिमा धृतिः वर्तते। पुरा ये ऐश्वर्यं द्विप्रकारं प्रोक्तं सर्वाधारत्वं सर्वधारकत्वं सर्वनियामकत्वं च। सर्वाधारकत्वं सर्वनियामकत्वे सति भवतु नाम पारमेश्वर महिमा तथापि दहराकाशे धृतिः न श्रूयते। दहराकाशे धृतिः नाम क्वचित् न प्रसिद्धम्। अथ य आत्मा इति अथ शब्देन दहराकाश प्रकरण विच्छेदात् इति आशंका निराकरणात्। तत्र कथं न श्रूयते यत्र भिन्नम् एव प्रकरणम् अस्मिन् दहराकाश इति उक्ते सति ये दहराकाशस्य अत्र प्रसंग एव नास्ति। ततो आत्मनः प्रसंगः वर्तते। अथ या आत्मा स सेतुर्विधृतिः तेषां लोकानाम् असम्भेदाय इति पारमेश्वरो महिमा। Thank you, Miracle Delivery. Kung what up? Yali ke काम start. तो एष सेतुर्विधरणम् अत्र धृतिः नाम पारमेश्वरो महिमा वरं स्यात् तथापि दहराकाशे धृतिर्नाम न प्रासंगिकम्। अथ य आत्मा इत्यथ शब्देन दहराकाश प्रकरण विच्छेदात् इत्याशंका निराकरणार्थम् अस्याम् अस्मिन् उपलब्धेः इति सूत्रशेषम् अस्य महिमनो अस्मिन् दहराकाश एषोपलब्धेरित्यर्थपरतया व्याचष्टे अस्मिन् दहराकाशः। धृतेश्च महिमनो अस्य अस्मिन् दहराकाशे उपलब्धेः यतो हि उपलब्धम् अतएव धृतेश्च यत धृतिः सेषु धृतिः तच्च परमाकाशस्य परमाकाश अंतर्वर्ती परमेश्वरः स्वशक्तिशबलितस्य परमेश्वरस्य एवं भवति। य आत्मा अधशब्देन दहराकाश प्रकरण विच्छेदात् इत्याशंका निराकरणार्थम् अस्याम् अस्मिन् उपलब्धे इति सूत्रं सूत्रशेषम् अस्य महिमनो अस्मिन् दहराकाश अस्याम् अर्थ अस्या महिम्नः अस्याम् अस्मिन् अस्य महिम्नः अपि षष्ट्यन्तम् अस्याम् इति सप्तम्यन्तम् अस्याम् अस्मिन् इति सप्तम्यन्तम् और अस्य महिम्नोः महिम्नः षष्ट्यन्तम् एवं अस्यावधेः सूत्रशेषस्य महिम्नो अस्मिन् दहराकाश एव उपलब्धिरर्थपया अर्थपरा व्याचष्टे अस्मिन् दहराकाश इति स आत्मा इति प्रकृतपरामर्शिनो यत्त पदस्य आत्मशब्दस्य च प्राग्दहराकाशो प्रयुक्तस्य विद्यमानतया सैतत्वादिवर्णनस्य तदन्यविषयत्वं न संभवति। अतएव महिम्नः इत्यस्य धृतेः महिम्नः अस्याम् अस्मिन् इत्यादि पदानाम् उपलब्धेः इत्यादि पदानां परमेश्वर एव एषां प्रयोगः प्रासंगिकम् और परमेश्वर व्यतिरिक्ते एतेषां संगतिः न लगति। तो वादिना यदा शंकितं यत् तत्र स एष आत्मा विधृति लोकानां संभेदाय तत्र आत्मा इति पदात् हृदयाकाश एव अत्र अस्य अर्थः सम्यक् न लगति। तो एतावता विरमिष्यामः। श्वः ये चिदगन चंद्रिकाया स्वाध्याय श्वः चलिष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विदाय विधायिने चिदानन्दघनस्वात्म परमार्थावभासिने। No, no,